वंदे रम्यजामातरं मुनिं श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि यो नित्यमच्युतपदाम्बुजयुग्मरूपव्यामोहतस्तरितराणि तृणाय मेनेऽस्मद्गुरोः भगवतोऽस्य जयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। गीतासु गीता कर्तव्यागिमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। श्रीमद्गीताभाष्ये पञ्चदशः अध्यायः अयं पुरुषोत्तमयोगः विभूतियोगः। अयं पुरुषोत्तमः स्वयं अहमेव जीवभूतः अपि भूत्वा भवामि। श्रोत्र चक्षुस्त्वक् इत्यादि इन्द्रियरूपेण अपि अहमेव भवामि। विषयोपभोग उपभोगादिकमपि अहमेव भवद्भिः सह भूत्वा करोमि। जीवः विषयोपभोग उपभोगं करोति चेदपि तदधिष्ठानं तत्र ममैव भवति इत्युक्त्वा उत्क्रामन्तं भुञ्जानं एनं आत्मानं विमूढाः न पश्यन्ति। ज्ञानचक्षुषः एव एतदवलोकयितुमर्हन्ति इत्यादिकञ्च उपपाद्य इदानीमत्र एकादशः श्लोकः। यतन्तो योगिनश्चैवं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। यतन्तः योगिनः सर्वदा प्रयत्नं कुर्वाणाः योगिपुरुषाः परमात्मना सह योगं सम्बन्धमेव सार्वकालिकरूपेण परिरक्षणरताः इत्यर्थः। ते आत्मनि अवस्थितं एनं पश्यन्ति। पश्यन्त्यात्मन्य अवस्थितं आत्मनि अवस्थितं एनं योगिनः पश्यन्ति। ये परं अचेतसः नाम चेतो रहिताः अशुद्धचित्ताः इत्यर्थः। ते अविवेकिनः अकृतात्मानः अतः यत्नं कुर्वन्ति चेदपि एनं न पश्यन्ति। आत्मदर्शनं कर्तुं येते शक्ताः न भवन्ति नाम शरीरात् एतस्मात् सर्वथा भिन्नरूपेण एनं जीवात्मानं द्रष्टुमेव नार्हन्ति इत्यर्थः। यतोहि अविवेकिनः अतः द्रष्टुं नार्हन्ति।
न शक्नुवन्ति इत्यर्थः। तदेव उपपादयन्ति भाष्यकाराः मत् प्रपत्ति पूर्वकं कर्म योगादिषु यतमानाः। मत् प्रपत्ति पूर्वकं मयि शरणागताः प्रपदन कुशलाः योगिनः। परमपुरुषे योगः इति चेत् परमपुरुषे शरणागताः शरणवरणत्वेन रूपेण अन्तिमोपायत्वेन रूपेण स्पष्ट प्रतिपत्ति पूर्वकं तस्मिन्नेव लीनाः। एनं विहाय अन्यः कोऽपि अस्मत्कृते उपायरूपेण भवितुमेव नार्हति इति विनिश्चित्य तस्मिन् लीनाः। आश्रमोचितं वर्णोचितं च निखिलं च दायित्वोचितं कर्मादिकं च निखिलं तद्योगे एव विद्यमानास्सन्तः तद्योगार्थमेव कुर्वन्ति। अतः कर्मयोगादिषु यतमानाः कर्मयोगज्ञानयोगादिषु प्रयत्नरताः परन्तु प्रपदनशीलाः शरणागताः। अतः अन्तःकरणं निर्मलं शुद्धं शुद्धचेतसः निर्मलान्तःकरणाः योगिनः। योगाख्येन चक्षुषा परमपुरुषेण सह योऽयं योगः सम्बन्धो वर्तते अनितरसाधारणः सम्बन्धविशेषः। तेनैव एते आत्मानं प्रकृत्यपेक्षया भिन्नत्वेन रूपेण शरीरात् अतिरिक्तत्वेन रूपेण अवगन्तुमर्हन्ति। अन्ये तु न अन्ये तु अवगच्छन्ति इव चिन्तयन्ति परन्तु स्पष्टप्रतिपत्तिः न भवति। क्षणानन्तरमपि पुनः शरीरसम्बन्धि सुखभोगादिष्वेव निरताः भवन्ति तदाधारेणैव प्रवर्तिरताः भवन्ति। शरीरपरिरक्षणाधारेण शरीरसम्बन्धिपरिरक्षणाद्याधारेणैव पत्नीपुत्रादीनां धनकनकादिसम्बन्धादिकम् अवाप्य तत्रैव लीनाः भवन्ति। योगिनः तु एतत् अवजानन्ति। शरीरे अवस्थितमपि शरीरात् अतिरिक्तम् अवगन्तुं समर्थाः। अतः वदन्ति शरीरे आत्मनि चक्षुषा आत्मनि शरीरे अवस्थितमपि शरीरात् विविक्तं स्वेन रूपेण अवस्थितं येनं पश्यन्ति। आत्मनि अवस्थितमपि आत्मानं जीवं शरीरात् अतिरिक्तं पश्यन्ति। प्रकृतिमण्डले लीनमपि प्रकृत्यपेक्षया भिन्नत्वेन रूपेण एनम् आत्मानम् अवगन्तुमर्हन्ति। विवेकिनः योगिनः शरणागताः परमपुरुषशरणवरणशीलाः। अन्ये यतमानाः अपि यदि परमपुरुषे शरणागतिर्नास्ति प्रपत्तिर्नास्ति परमपुरुषं सम्यगाश्रित्य न वर्तन्ते असमाश्रिताः ये सन्ति तत्तादृशाः यतमानाः अपि अकृतात्मानः यत्कर्तव्यम् आत्मानमुद्दिश्य तन्न कुर्वन्ति सम्यगाश्रयणादिकं न कुर्वन्ति समाश्रयणादिकं न कुर्वन्ति। योग्यम् उत्तमम् आचार्यम् अवलम्ब्य
परम पुरुष शरणागतिम ये न कुर्वन्ति ते हि अकृतात्मानः तत्तादृशाः प्रपत्ति विरहिणः। प्रपत्ति विरहादेव हेतोः मनसि संस्कारः नास्ति, अतः संस्कार रहिताः समाश्रयणेन आत्मनः अंतःकरण द्वारा योयम् संस्कारो भवति सः संस्कारो नास्ति। अतः असंस्कृतमनः असंस्कृतात्मानः संस्कार विहीनः प्रपत्ति रहितत्वादेव हेतोः समाश्रयण रहितत्वादेव हेतोः असंस्कृतमनसः असंस्कृतमनसः इमे। अतः चेतः अस्ति चेदपि नास्ति पर्यायम्। अतः अचेतसः संस्कार रहितं मनः मनोरहित समानमेव। अतः अचेतसः आत्मावलोकन समर्थ चेतोरहिताः। मनः अस्ति, मनसा केवलं विषय विचिन्तनमेव कर्तुं शक्नुवन्ति, पत्नी पुत्रादि विचिन्तनमेव कर्तुं शक्नुवन्ति, सुख भोगादिकं तद् सुख भोगादि साधनभूत धनकनकादि चिन्तनमेव कर्तुं शक्नुवन्ति। अतः अचेतसः आत्मावलोकन समर्थ चेतो रहिताः। केवलं विषयोपभोग चिन्तन समर्थ चेतो विशिष्टाः। अतः तान् अचेतसः इत्येवं रूपेण उपपादयन्ति। आत्मावलोकनसमर्थचेतोरहिताः एनम् आत्मानम् शरीरे एव विद्यमानम् एनम् आत्मानम् जीवम् शरीरात् विविक्तरूपेण अतिरिक्तत्वेन रूपेण भिन्नरूपेण चिन्तयितुमपि न शक्नुवन्ति, न पश्यन्ति। न एनं पश्यन्ति एनम् आत्मानं येतेः न पश्यन्ति, केवलं ज्ञानचक्षुषः एव पश्यन्ति। यतन्तो योगिनश्चैवं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। इदानीं यद्यपि ममैवांशः इत्येवं रूपेण उपपादितम्, अस्मिन् जीवलोके अपि प्रकाशकरूपेण ज्योतिषामपि ज्योतिस्त्वेन रूपेण विद्यमानाः ये परं रविचन्द्र अग्न्यादयः वर्तन्ते, ग्रहनक्षत्रतारादिरूपेण च वर्तन्ते, ते सर्वेपि ममैव अंशाः, मदधीनाः भूत्वा एव जगत्प्रकाशादिकं कुर्वन्ति इति तेषामपि स्वविभूतित्वेन रूपेणैव अर्जुनस्य कृते विवेकम् उपदिशति। एनम् एवं रविचन्द्राग्नीनाम् इन्द्रियसन्निकर्षविरोधितमसन्तमसनिरसनमुखेन इन्द्रियानुग्राहकतया प्रकाशकानां ज्योतिष्मतामपि प्रकाशकं ज्ञानज्योतिः आत्मा आत्मा मुक्तावस्थो जीवावस्थश्च भगवद्विभूतिः इत्युक्तम्। तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः इति। इदानीं
रविः चंद्रः अग्निः एते सर्वे अपि ज्योतिषामपि ज्योतिस्वरूपेण विद्यमानाः एते सर्वे अपि ज्योतयः प्रकाशकाः लौकिक ज्योतिः यद्वर्तते तेषामपि ज्योतिः रविचन्द्रादीनां सूर्यादीनां सकाशात् आयाति तेषामपि ज्योतिः तेषां कृते अपि ज्योतिः प्रकाशः परमपुरुषः सकाशात् भवति अतः ज्योतिष्मतां एतेषां रविचन्द्रादीनाम् अपि प्रकाशकः अयं परमपुरुषः अथवा आत्मा नाम कोऽर्थः जीवा परमात्मा तु अस्त्येव केवलं ज्योतिस्वरूपेण रविचन्द्रादिकमस्ति चेत् तेन दर्शनं न भवति यदि अयम् आत्मा स्वप्रकाशरूपेण वर्तते जीवः तदानीमेव तद् द्रष्टुं शक्नोति केवलं दर्शनमपि न भवति दर्शनं तमोनिरसनद्वारा भवति केवलं तमोनिरसनमेव रविचन्द्रादयः कुर्वन्ति अहं पुरतो विद्यमानं घटपटादिकं पुस्तकादिकम् अवलोकयामि केन चक्षुषा कः अहम् अहमिति चेत् इदं शरीरं न अपि तु आत्मा अहम् आत्मा पुस्तकं साक्षात् करोमि चक्षुषा केवलं चक्षुषा अत्र पुस्तकमस्ति चेत् अहं साक्षात् कर्तुं न प्रभवामि तदर्थं प्रकाशः अपेक्षितः योऽयं प्रकाशः सूर्यः चन्द्रः नक्षत्रम् इत्यादिभ्यः आयाति नाम यदा सूर्यचन्द्रादयः अत्र विद्यमानम् अन्धकारं तमः तस्य निराकरणं कुर्वन्ति दूरीकरणं कुर्वन्ति निरसनं कुर्वन्ति तदानीमेव अहम् इदं पुस्तकं द्रष्टुं शक्नोमि इन्द्रियं यद्यपि साधनरूपं वर्तते तथापि केवलमिन्द्रियमस्ति चेदपि रविचन्द्रादयस्सन्ति चेदपि पुस्तकम् अत्र पुरतो वर्तते चेदपि अहं द्रष्टुं न प्रभवामि यावता अहम् आत्मा जीवः न इच्छामि न प्रवृत्तो भवामि नाम स्वप्रकाशरूपेण विद्यमानः अयं जीवः कर्तृरूपेण साक्षात्कर्तुम् इच्छति चेदेव एतत् पुस्तकं साक्षात्कर्तुम् अर्हति अन्यथा तु न अतः ज्योतिषां रविचन्द्रादीनाम् अपेक्षया अपि अयं जीवः स्वप्रकाशः मुक्तावस्थो वा भवेत् जीवावस्थो वा भवेत् नाम बद्धावस्थो वा भवेत् सः अयं जीवः अपि परमपुरुषः एव विभूतिः परमपुरुषः एव स्वयं वक्ति अहं जीवभूतः प्रसन्नात्मा तत्र भूत्वा विषयाणाम् उपसेवनादिकं करोमि इति वक्ति अतः रविचन्द्रादीनामपेक्षयापि योऽयं जीवभूतः वर्तते सोऽपि भगवद्विभूतिः इति तु तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः इत्यत्र तु उपपादितं तदपि जीवभूतः सनातनः इति यथा अहं नित्यः तथा अयं जीवः अपि नित्यः इति इदानीं बहिः रविचन्द्रादिकं यद्वर्तते तदपि मद्विभूतिभूतमेव अहमेव तत्रापि अन्तर्यामिरूपेण भूत्वा तेषां परस्तात् प्रकाशं प्रसारयामि यदि अहं न भवामि तर्हि ते रविचन्द्रादयः प्रकाशकारकाः अपि न भवितुमर्हन्ति इत्याकारकम् इदम्
అత్యంతం ముఖ్యం రహస్యం చ తత్వం అర్జునం నిమిత్తం కృత్వా ఉపదిశతి భగవాన్ శ్రీకృష్ణ. ఇదానీం అచిత్ పరిణామ విశేషభూతం. అచిత్ పరిణామస్యైవ ఖలు సూర్యచంద్రాదయ తత్తత్ శరీరం ఉపాదాయ అవతిష్టంతే. తాదృశానాం ఆదిత్యాదీనాం అపి ఆదిత్యాదయః కే జ్యోతిష్మంతః ప్రకాశ విశిష్టాః తేషాం కృతే అపి ప్రకాశః జ్యోతిః అహమేవ. అతః జ్యోతిష్మతాం జ్యోతిః అపి అహమేవ. ఇచేత్ మద్విభూతిః ఏవ మదైశ్వర్యమేవ. అతః స్పష్టయతి ఆదిత్యే యత్తేజః చంద్రమసి యత్తేజః నక్షత్రగ్రహతారాదిషు యత్తేజః తత్ మామకం విద్ధి యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. సంపూర్ణ ప్రపంచస్యైవ ప్రకాశం కరోతి ఆదిత్యః. అఖిలం జగత్ ఆదిత్యః భాసయతే తద్గత తేజోద్వారా. ఆదిత్యగతం తేజః జగత్ భాసయతే. ఆదిత్యః న భాసయతే. ఆదిత్యస్తు ఏకం శరీరం. తద్గత తేజః భాసయతే. తద్గత తేజః కః అహమేవ. యథా ఏతచ్చరీరగతః జీవః అహమేవ నామ జీవరూపేణ అహమేవ భూత్వా విషయోపసేవనాదికం కారయామి. తద్వత్ ప్రకాశరూపేణ తేజః అపి అహమేవ. పూర్ణిమాదిషు శుక్లపక్షే చ చంద్రమసి యత్తేజః వర్తతే ప్రకాశః వర్తతే తదపి అహమేవ. తావత్ కిం లౌకికే ప్రపంచే అత్ర విద్యుద్రూపేణ తేజోరూపేణ చుల్లికారూపేణ దీపాదిరూపేణ యద్వర్తతే తత్ర యత్తేజః తదపి అహమేవ. మామకమేవ తత్తేజః. మదీయం తేజః అహం మదీయం తేజః తత్ర అగ్నౌ చంద్రమసి భాస్కరే నియచ్చామి యోజయామి అతః ప్రకాశో భవతి. అతః మామకం తేజః విద్ధి అఖిలస్య జగతః భాసకం ఏతేషాం ఆదిత్యాదీనాం చ యత్ తేజః తత్ మదీయం తేజః తైః తైః ఆరాధితేన మయా తేభ్యో దత్తం. తే మమ ఆరాధనమకురువన్ మచ్చరణాగతాః అభవన్ అతః తేభ్యః దత్తం. అతః తే ప్రకాశయంతి. యే యత్ ప్రార్థయంతే తత్ తేభ్యః యచ్ఛామి అతః తత్ తే అన్యేభ్యః వినియోగం కురువంతి. లోకే నిధిం ఐశ్వర్యం కామయంతః ప్రవృత్తిరతాః బహవః భవంతి. అతః తే మమ శరణమాగత్య తత్ ప్రార్థయంతే అతః తేభ్యః తేషాం కర్మానుగుణం అపరిమితం ఐశ్వర్యాదికం ప్రయచ్ఛామి. మయా ప్రదత్తమేవ ఐశ్వర్యముపాదాయ తే అన్యత్ర అత్ర తత్ర సర్వత్ర ఇత్యేవం రూపేణ వినియోగాదికం కృత్వా లోకే దానినాం అగ్రగణ్యాః భవంతి. అతః తే మచ్చరణం శరణవరణం కృత్వా ఏతత్ ప్రాప్నువంతి. అతః తద్ ఐశ్వర్యమపి అహమేవ. అతః ఏతత్ స్పష్టయతి తత్ తేజో విద్ధి మామకం అఖిలస్య జగతః భాసకం
मया अतः तैः आराधितेन मया तेभ्यः दत्तम् इति विद्धि। यदादित्यगतं तेजो जगद्भासयते अखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। अग्रे त्रयोदशः। तावत् किम् या इयं पृथिवी अवलोक्यमाना वर्तते सा पृथिवी सर्वेषां धारणं करोति पूर्णरूपेण सर्वेषां चेतनाचेतनरूपेण विद्यमानस्य अस्य प्रपञ्चस्यैव परिपूर्णरूपेण धारणं पृथिवी करोति। तादृशपृथिव्यां या धारणशक्तिः अस्ति सा शक्तिः अपि अहमेव। सूर्यचन्द्रादौ विद्यमानतेजः अहम् पृथिव्यां विद्यमानः धारकशक्तिः बहूनां नगराणां धारणं करोति ग्रामाणां पशु प्राणिनां जनानां च सर्वेषां धारणं करोति। अस्माकं भोग भोग्योप भोगोपकरणादीनां च सर्वेषां धारणं करोति। तादृशधारणशक्तिः अपि अहमेव। पृथिव्याः भूतधारिण्याः धारकत्वशक्तिः अपि मदीया। कामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः। अहं गाम् आविश्य पृथिवीम् आविश्य आसमन्तात् विषप्रवेशः प्रवेशे आसमन्तात् पृथिवीं प्रविश्य इत्यर्थः। अहमेव परिपूर्णरूपेण पृथिवीं प्रविश्य ओजसा पृथिवीं धारयामि। ओजसा ओजोरूपेण सामर्थ्येन अहं पृथिव्याः धारणं करोमि। एवम् ओजसा भूतानि धारयामि पृथिव्यप्तेजो वायु आकाशरूपेण विद्यमानं भूतपञ्चकं यद्वर्तते सर्वं पाञ्चभौतिकमेव खलु पदार्थजातम्। अतः भूतानामेव धारणं करोमि इति चेत् भूतभवानां एतेषां पाञ्चभौतिकानामपि धारणम् अहमेव करोमि। न केवलं तावदेव औषधीः सर्वाः अपि पुष्णामि सस्यादिकं तरुगुल्मादिकं पर्वतादिकं महीधरादिकं समुद्रादिकं कासारादिकं नद्यादिकं सर्वमपि सन्धार्य ओषधीनाञ्च सस्यादीनाञ्च एतेषां पोषणमपि करोमि। पर्वतादीनां पोषणं समुद्रादीनां पोषणं समेषां सर्वेषामपि पोषणम् अहमेव करोमि। कथं सोमो भूत्वा सोमस्वरूपो भूत्वा औषधिस्वरूपो भूत्वा रसात्मकः भूत्वा यावता अन्नपानादिकं न भवति तावता अस्माकं पोषणं न भवति। अन्नपानादिषु रसरूपेण सोमरूपेण रसरूपेण औषधिरूपेण अहमेव भवामि। यथा आदित्ये तेजोरूपेण भवामि तथा धान्यादिषु रसरूपेणापि अहमेव भवामि। अतः यत् लेह्यचोष्यादिकं वयं भुञ्जामहे तत्र रसस्वरूपः अपि सः परमपुरुषः एव। अतः रसो वै सः इति उपनिषत् गायति। अहं पृथिवीम् आविश्य सर्वाणि भूतानि ओजसा ओजः इति चेत् एकं सामर्थ्यम् अप्रतिहतं सामर्थ्यम् तस्य प्रतिद्वन्द्वी विरोधी एव न भवति तादृशेन सामर्थ्येन
अप्रतिहत सामर्थ्येन अहम् धारयामि तथा अहम् अमृत रसमयः सोमो भूत्वा अमृतस्वरूपो भूत्वा सोमो नाम अमृतम् मृतिरेव नास्ति तादृशरसः रसस्य मृतिरस्ति वा नास्त्येव तादृशरूपेण भूत्वा अहम् सर्वौषधीः या यद्यद् वर्तते औषध्यादिकं सस्यादिकं तरुगुल्मादिकं सर्वमपि अहं धारयामि पुष्णामि पोषणं करोमि यावता अहं रसो भूत्वा तत्र औषधिस्वरूपेण सस्यादिषु प्रविष्टः न भवामि तावता तत्सस्यं विवृद्धं भूत्वा फलादिकमेव न यच्छेत् अतः अहमेव पुष्णामि गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः तावता किम् यद्भवन्तः सर्वेऽपि अशनादिकं कुर्वन्ति भोजनादिकं कुर्वन्ति अश्नन्ति तत्रापि तदानीमपि भुक्तस्य पाकादिकम् उदरे अहमेव वैश्वानरो भूत्वा पचामि पाकं करोमि इति वक्ति हे अर्जुन भवदन्तः पाकादिकार्ये अपि वैश्वानररूपेण अहमेव वर्ते अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् वैश्वानरो भूत्वा वैश्वानरस्वरूपेणैव सर्वेषां प्राणिनां देहम् आश्रित्य वर्ते प्राणवतां सस्यादीनां प्राणिनां तिर्यग्जन्तूनां क्रिमिकीटादीनां समस्तमनुष्याणां तत्र वर्णभेदो नास्ति आश्रमभेदो नास्ति कोऽपि नास्ति सर्वेषां देहमाश्रित्य अहं वर्ते वैश्वानररूपेण वर्ते प्राणवायुः अपानवायुः एतत् सर्वमपि समानं करोमि नाम प्राणवायुः समा अपानवायुः इत्यादिकं यावता भवेत् तावता एव खलु वैश्वानरः प्रज्वलितो भवितुमर्हति अन्यथा अधा तद्गतिः अपि प्राणापा प्राणवायोः अपानवायोः गत्यादिकमपि निखिलं समं कृत्वा वैश्वानर अग्निना यथा पाको भवेत् तथा अहमेव करोमि वैश्वानरस्वरूपेण तत्र भूत्वा अहं पचामि इति वक्ति पाकं करोमि किं पाकम् यद्यद् भुङ्क्ते तत् सर्वस्यापि किं भुङ्क्ते चतुर्विधमन्नं भुङ्क्ते भक्ष्यं भोज्यं लेह्यं चोष्यं तस्य सर्वस्यापि अहं पाकं करोमि पचामि पचाम्यन्नं चतुर्विधं वैश्वानरः जाठराग्निः भूत्वा सर्वेषां प्राणिनां देहमाश्रितः तैः भुक्तं खाद्यलोचोष्यलेह्यपेयादिकं खाद्यं खादनयोग्यं लेह्यम् एवं चोष्यं पेयम् एतत् सर्वमपि चतुर्विधमपि अन्नम् अहं समायुक्तः सन् पचामि प्राणवायुः अपानवायुः अनयोः गतिः वृत्तिः तद्भेदसमायुक्तः वृत्तिभेदसमायुक्तः सन् पचामि
प्राणापानादीनां वृत्तिभेदादिकमपि यथा आयोजनपूर्वकं भवेत् तदपि अहं करोमि कृत्वा पचामि। मत्कृते पाकार्थम् अन्येषां सहयोगिनाम् अपेक्षा नास्ति। प्राणापानादीनां समायोजनमपि अहमेव करोमि नाम पाकार्थम् अपेक्षितं सामग्री समुदयादिकमपि अहमेव योजयामि इत्यर्थः। अतः प्राणापानसमायुक्तः सन् अहं पचामि इति स्पष्टरूपेण अहमेव भवताम् उदरादिष्वपि वैश्वानरस्वरूपः नाम मद्विभूतिः एव भवत्सु अपि सर्वत्रापि वर्तते। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। अग्रे पञ्चदशः श्लोकः। अहमेव सर्वत्र भवामि इत्यस्य किं कारणम्? ऋजत् ममैव सर्वत्रापि हृदि अवस्थितिः अतः मत्परस्तादेव एतत् सर्वं भवति। केन्द्रस्थाने अहमस्मि अतः मदीयं दायित्वम्। अहम् अध्यक्षः अतः अध्यक्षरूपेण मयि दायित्वस्य विद्यमानत्वात् अहमेव एतत् सर्वं निर्वहामि इति अग्रे स्पष्टयति। तदालोकयामः।